श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। ज्ञानानन्दमयं देवम् निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानाम् हयग्रीवमुपास्महे ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। स्वतः सिद्धं शुद्ध स्फटिकमणिभूभृत्प्रतिभटम् सुधासद्रीचिभिः द्युतिभिरवदातत्त्रिभुवनम् अनन्तैस्त्रय्यन्तैः अनुविहितहेशाहलहलम् हताशेषावद्यम् हयवदनमीडीमहिमः स्वतः सिद्धं शुद्धस्फटिकमणिभूभृत्प्रतिभटम् सुधासद्रीचिभिर्द्युतिभिरवदातत्त्रिभुवनम् अनन्तैस्त्रय्यन्तैरनुविहितहेशाहलहलम् हताशेषावद्यं हयवदनमीडीमहिमः समाहारः साम्नां प्रतिपदमृचां धामयजुषाम् लयः प्रत्यूहानां लहरिविततिर्बोधजलधेः कथादर्पक्षुभ्यत्
कथादर्पक्षुभ्यत् कथककुलकोलाहलभवम् कथककुलकोलाहलभवम् हरत्वन्तर्ध्वान्तम् हयवदनहेशाहलहलः हयवदनहेशाहलहलः समाहारः साम्नां प्रतिपदमृचां धामयजुषां लयः प्रत्यूहानां लहरिविततिर्बोधजलधेः कथादर्पक्षुभ्यत्कथककुलकोलाहलभवम् हरत्वन्तर्ध्वान्तं हयवदनहेशाहलहलः प्राचीसन्ध्या काचिदन्तर्निशायाः प्रज्ञादृष्टेः अञ्जनश्रीरपूर्वा वक्त्रीवेदान् भातु मे वाजिवक्त्रा वागीशाख्या वासुदेवस्य मूर्तिः प्राचीसन्ध्या काचिदन्तर्निशायाः प्रज्ञादृष्टेरञ्जनश्रीरपूर्वा वक्त्रीवेदान् भातु मे वाजिवक्त्रा वागीशाख्या वासुदेवस्य मूर्तिः विशुद्ध विज्ञानघनस्वरूपम् विज्ञानविश्राणन बद्धदीक्षम् दयानिधिं देहभृतां शरण्यं देवं हयग्रीवम् अहं प्रपद्ये विशुद्धविज्ञानघनस्वरूपं विज्ञानविश्राणनबद्धदीक्षं दयानिधिं देहभृतां शरण्यं देवं हयग्रीवमहं प्रपद्ये अपौरुषेयैः
अपि वाक्प्रपञ्चैः अपि वाक्प्रपञ्चैः अद्यापि ते भूतिम् अद्यापि ते भूतिम् अदृष्टपाराम् अदृष्टपाराम् स्तुवन्नहम् मुग्ध इति त्वयैव कारुण्यतो नाथ कटाक्षणीयः अपौरुषेयैरपि वाक्प्रपञ्चैः अद्यापि ते भूतिमदृष्टपाराम् स्तुवन्नहं मुग्ध इति त्वयैव कारुण्यतो नाथ कटाक्षणीयः दाक्षिण्यरम्या गिरिशस्य मूर्तिः देवी सरोजासन धर्मपत्नी व्यासादयोऽपि व्यपदेश्य वाचः स्फुरन्ति सर्वे तव शक्तिलेशैः दाक्षिण्यरम्या गिरिशस्य मूर्तिः देवी सरोजासन धर्मपत्नी व्यासादयोऽपि व्यपदेश्य वाचः स्फुरन्ति सर्वे तव शक्तिलेशैः मन्दो भविष्यन् नियतं विरिञ्चः वाचां निधे वञ्चितभागधेयः दैत्यापनीतान् दययैव भूयोऽपि अध्यापयिष्यः निगमान्न चेत्त्वम् मन्दो भविष्यन्नियतं विरिञ्चः वाचां निधे वञ्चितभागधेयः दैत्यापनीतान् दयैव भूयोऽपि अध्यापयिष्यो निगमान्न चेत्त्वम् वितर्कडोलाम् व्यवधूय सत्त्वे
बृहस्पतिं वर्तयसे यतस्त्वं तेनैव देव त्रिदशेश्वराणाम् अस्पृष्ट डोलायितमाधिराज्यम् वितर्कडोलां व्यवधूय सत्त्वे बृहस्पतिं वर्तयसे यतस्त्वं तेनैव देव त्रिदशेश्वराणाम् अस्पृष्टडोलायितमाधिराज्यम् अग्नौ समिद्धार्चिषि सप्ततन्तोः आतस्थिवान् मन्त्रमयं शरीरम् अखण्डसारैः हविषां प्रदानैः आप्यायनं व्योमसदां विधत्से अग्नौ समिद्धार्चिषि सप्ततन्तोः आतस्थिवान् मन्त्रमयं शरीरम् अखण्डसारैर्हविषां प्रदानैः आप्यायनं व्योमसदां विधत्से यन्मूलमीदृक् प्रतिभाति तत्त्वम् यामूलमाम्नाय महाद्रुमाणाम् तत्त्वेन जानन्ति विशुद्धसत्त्वाः त्वामक्षराम् अक्षरमातृकां ते यन्मूलमीदृक् प्रतिभाति तत्त्वं यामूलमाम्नाय महाद्रुमाणाम् तत्त्वेन जानन्ति विशुद्धसत्त्वाः त्वामक्षरामक्षरमातृकां ते अव्याकृतात् व्याकृतवानसि त्वम् नामानि रूपाणि च यानि पूर्वं शंसन्ति तेषाम्
शंसन्ति तेषां चरमां प्रतिष्ठाम् वागीश्वरत्वाम् त्वदुपज्ञवाचः अव्याकृताद्व्याकृतवानसि त्वं नामानि रूपाणि च यानि पूर्वं शंसन्ति तेषां चरमां प्रतिष्ठां वागीश्वरत्वां त्वदुपज्ञवाचः मुग्धेन्दुनिष्यन्द विलोभनीयाम् मूर्तिं तवानन्द सुधाप्रसूतिं विपश्चितश्चेतसि भावयन्ते वेलामुदारामिव दुग्धसिन्धोः मुग्धेन्दुनिष्यन्दविलोभनीया मूर्तिं तवानन्द सुधाप्रसूतिं विपश्चितश्चेतसि भावयन्ते वेलामुदारामिव दुग्धसिन्धोः मनोगतं पश्यति यः सदा त्वाम् मनीषिणां मानसराजहंसं स्वयं पुरोभाव विवादभाजः किं कुर्वते तस्य गिरो यथार्हम् मनोगतं पश्यति यः सदा त्वां मनीषिणां मानसराजहंसं स्वयं पुरोभावविवादभाजः किं कुर्वते तस्य गिरो यथार्हम् अपि क्षणार्धम् कलयन्ति ये त्वाम् आप्लावयन्तम् विशदैर्मयूखैः वाचां प्रवाहैः
अनिवारितैस्ते मन्दाकिनीं मन्दयितुं क्षमन्ते अपि क्षणार्धं कलयन्ति ये त्वाम् आप्लावयन्तं विशदैर्मयूखैः वाचां प्रवाहैरनिवारितैस्ते मन्दाकिनीं मन्दयितुं क्षमन्ते स्वामिन् भवध्यान सुधाभिषेकात् वहन्ति धन्याः पुलकानुबन्धम् अलक्षिते क्वापि निरूढमूलम् अङ्गेष्विवानन्दतुम् अङ्कुरन्तम् स्वामिन् भवध्यानसुधाभिषेकात् वहन्ति धन्याः पुलकानुबन्धम् अलक्षिते क्वापि निरूढमूलम् अङ्गेष्विवानन्दथुमङ्कुरन्तम् स्वामिन् प्रतीचा हृदयेन धन्याः त्वध्यानचन्द्रोदय वर्धमानम् अमान्तमानन्द पयोधिमन्तः पयोभिरक्ष्णाम् परिवाहयन्ति स्वामिन् प्रतीचा हृदयेन धन्याः त्वध्यानचन्द्रोदयवर्धमानम् अमान्तमानन्दपयोधिमन्तः पयोभिरक्ष्णाम् परिवाहयन्ति स्वैरानुभावाः त्वदधीनभावाः समृद्धवीर्याः त्वदनुग्रहेण विपश्चितो नाथ तरन्ति मायाम् वैहारिकीम् मोहनपिञ्चिकां ते
मोहनपिञ्छिकां ते स्वैरानुभावास्त्वदधीनभावाः समृद्धवीर्यास्त्वदनुग्रहेण विपश्चितो नाथ तरन्ति माया वैहारिकीं मोहनपिञ्छिकां ते प्राङ्निर्मितानां तपसां विपाकाः प्रत्यग्रनिःश्रेयस संपदो मे समेधिशीरन् तव पादपद्मे संकल्प चिन्तामणयः प्रणामाः प्राङ्निर्मितानां तपसां विपाकाः प्रत्यग्रनिःश्रेयससम्पदो मे समेधिशीरंस्तव पादपद्मे सङ्कल्पचिन्तामणयः प्रणामाः विलुप्तमूर्धन्य लिपिक्रमाणां सुरेन्द्रचूडापद लालितानां त्वदङ्घ्रिराजीव रजः कणानां भूयान् प्रसादः मयि नाथ भूयात् विलुप्तमूर्धन्यलिपिक्रमाणां सुरेन्द्रचूडापदलालितानां त्वदङ्घ्रिराजीवरजः कणानां भूयान् प्रसादो मयि नाथ भूयात् परिस्फुरन्नूपुर चित्रभानो प्रकाशनिर्धूत तमोनुषङ्गां पदद्वयीं ते परिचिन्महेन्तः प्रबोधराजीव विभातसन्ध्यां परिस्फुरन्नुपुरचित्रभानु प्रकाशनिर्धूततमोनुषङ्गां पदद्वयीं ते परिचिन्महेन्तः
प्रबोधराजीवविभातसन्ध्या त्वत्किङ्कर अलङ्करणोचितानां त्वयैव कल्पान्तर पालितानां मञ्जुप्रणादं मणिनूपुरं ते मञ्जूषिकां वेदगिरां प्रतीमः त्वत्किङ्करालङ्करणोचितानां त्वयैव कल्पान्तरपालितानां मञ्जुप्रणादं मणिनूपुरं ते मञ्जूषिकां वेदगिरां प्रतीमः सञ्चिन्तयामि प्रतिभादशास्तान् सन्धुक्षयन्तं समयप्रदीपान् विज्ञानकल्पद्रुम पल्लवाभं व्याख्यानमुद्रा मधुरं करं ते सञ्चिन्तयामि प्रतिभादशास्तान् सन्धुक्षयन्तं समयप्रदीपान् विज्ञानकल्पद्रुमपल्लवाभं व्याख्यानमुद्रा मधुरं करं ते चित्ते करोमि स्फुरिताक्षमालं सव्येतरं नाथकरं त्वदीयम् ज्ञानामृतोदञ्चन लम्पटानां लीलाघटी यन्त्रमिवाश्रितानां
चित्ते करोमि स्फुरिताक्षमालं सव्येतरं नाथकरं त्वदीयं ज्ञानामृतोदञ्चनलं पटानां लीलाघटीयन्त्रमिवाश्रितानाम् प्रबोधसिन्धोः अरुणैः प्रकाशैः प्रवालसङ्घातम् इवोद्वहन्तम् विभावये देवसपुस्तकं ते वामं करं दक्षिणमाश्रितानाम् प्रबोधसिन्धोररुणैः प्रकाशैः प्रवालसङ्घातमिवोद्वहन्तं विभावये देवसपुस्तकं ते वामं करं दक्षिणमाश्रितानाम् तमंसि भित्त्वा विशदैर्मयूखैः सम्प्रीणयन्तम् विदुषश्चकोरान् निशामये त्वाम् नवपुण्डरीके शरद्घने चन्द्रमिव स्फुरन्तम् तमंसि भित्त्वा विशदैर्मयूखैः सम्प्रीणयन्तं विदुषश्चकोरान् निशामये त्वां नवपुण्डरीके शरद्घने चन्द्रमिव स्फुरन्तम् दिशन्तु मे देव सदा त्वदीयाः दयातरङ्गानुचराः कटाक्षाः श्रोत्रेषु पुंसाम् अमृतं क्षरन्तीम् सरस्वतीं
सरस्वतीं संश्रितकामधेनुं दिशन्तु मे देव सदा त्वदीयाः दयातरङ्गानुचराः कटाक्षाः श्रोत्रेषु पुंसाममृतं क्षरन्तीं सरस्वतीं संश्रितकामधेनुं विशेषवित् पारिषदेषु नाथ विदग्धगोष्ठी समराङ्गणेषु जिगीषतो मे कवितार्किकेन्द्रान् जिह्वाग्रसिंहासनम् अभ्युपेयाः विशेषवित्पारिषदेषु नाथ विदग्धगोष्ठी समराङ्गणेषु जिगीषतो मे कवितार्किकेन्द्रान् जिह्वाग्रसिंहासनमभ्युपेयाः त्वां चिन्तयन् त्वन्मयतां प्रपन्नः त्वामुद्गृणन् शब्दमयेन धाम्ना स्वामिन् समाजेषु समेधिशीय स्वच्छन्दवादाहव बद्धशूरः त्वां चिन्तयन्स्त्वन्मयतां प्रपन्नः त्वामुद्गृणन् शब्दमयेन दाम्ना स्वामिन् समाजेषु समेधिशीय स्वच्छन्दवादाहव बद्धशूरः नानाविधानाम् अगतिः कलानाम् न चापि तीर्थेषु कृतावतारः ध्रुवं तवानाथ परिग्रहायाः
परिग्रहायाः नवं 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 पात्रमहं दयायाः पात्रमहं दयायाः नानाविधानामगतिः कलानां न चापि तीर्थेषु कृतावतारः ध्रुवं तवानाथ परिग्रहायाः नवं नवं पात्रमहं दयायाः अकम्पनीयानि अपनीतिभेदैः अलङ्कृशीरन् हृदयं मदीयं शङ्काकलङ्क अपगमोज्ज्वलानि तत्त्वानि संयञ्ची तव प्रसादात् अकम्पनीयान्यपनीतिभेदैः अलङ्कृशीरन् हृदयं मदीयं शङ्काकलङ्कापगमोज्ज्वलानि तत्त्वानि संयञ्चि तव प्रसादात् व्याख्यामुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीः अमृतविशदैः अंशुभिः प्लावयन् माम् आविर्भूयादनघमहिमा मानसे वागधीशः व्याख्यामुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन् माम् आविर्भूयादनघमहिमा मानसे वागधीशः
वागर्थसिद्धिहेतोः पठत हयग्रीव संस्तुतिं भक्त्या कवितार्किककेसरिणा वेङ्कटनाथेन विरचितामेताम् वागर्थसिद्धिहेतोः पठत हयग्रीव संस्तुतिं भक्त्या कवितार्किककेसरिणा वेङ्कटनाथेन विरचितामेताम् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। स्वतः सिद्धं शुद्धस्फटिकमणिभूभृत्प्रतिभटं सुधासद्रीचिभिर्द्युतिभिरवदातत्रिभुवनम् अनन्तैस्त्रय्यन्तैरनुविहितहेशाहलहलम् हताशेषावद्यं हयवदनमीडीमहिमहः। समाहारः साम्नां प्रतिपदमृचां धामयजुषां लयः प्रत्यूहानां लहरिविततिर्बोधजलधेः कथादर्पक्षुभ्यत्कथककुलकोलाहलभवम् हरत्वन्तर्ध्वान्तं हयवदनहेशाहलहलः। प्राचीसन्ध्या काचिदन्तर्निशायाः प्रज्ञादृष्टेरञ्जनश्रीरपूर्वा वक्त्री वेदान् भातु मे वाजिवक्त्रा वागीशाख्या वासुदेवस्य मूर्तिः। विशुद्धविज्ञानघनस्वरूपं विज्ञानविश्राणनबद्धदीक्षं दयानिधिं देहभृतां शरण्यं देवं हयग्रीवमहं प्रपद्ये। अपौरुषेयैरपि वाक्प्रपञ्चैः अध्यापिते भूतिमदृष्टपारां स्तुवन्नहं मुग्ध इति त्वयैव कारुण्यतो नाथ कटाक्षणीयः। दाक्षिण्यरम्या गिरिशस्य मूर्तिः देवी सरोजासनधर्मपत्नी व्यासादयोऽपि व्यपदेश्य वाचः स्फुरन्ति सर्वे तव शक्तिलेशैः। मन्दो भविष्यन्नियतं विरिञ्चः वाचां निधे वञ्चितभागधेयः। दैत्यापनीतान् दयैव भूयोऽपि अध्यापयिष्यो निगमान्न चेत्त्वम्। वितर्कडोलां व्यवधूय सत्त्वे बृहस्पतिं वर्तयसे यतस्त्वं।
तेनैव देव त्रिदशेश्वराणाम् अस्पृष्टडोलायितमाधिराज्यम् अग्नौ समिद्धार्चिषि सप्ततन्तोः आतस्थिवान्मन्त्रमयं शरीरम् अखण्डसारैर्हविषां प्रदानैः आप्यायनं व्योमसदां विधत्से यन्मूलमीदृक् प्रतिभाति तत्त्वं यामूलमम्नाय महाद्रुमाणां तत्त्वेन जानन्ति विशुद्धसत्त्वाः त्वामक्षरामक्षरमातृकां ते अव्याकृताद्व्याकृतवानसि त्वं नामानि रूपाणि च यानि पूर्वं शंसन्ति तेषां चरमां प्रतिष्ठां वागीश्वरत्वां त्वदुपज्ञवाचः मुग्धेन्दुनिष्यन्दविलोभनीयां मूर्तिं तवानन्दसुधाप्रसूतिं विपश्चितश्चेतसि भावयन्ते वेलामुदारामिव दुग्धसिन्धोः मनोगतं पश्यति यः सदा त्वां मनीषिणां मानसराजहंसं स्वयं पुरोभावविवादभाजः किं कुर्वते तस्य गिरो यथार्हम् अपि क्षणार्धं कलयन्ति ये त्वाम् आप्लावयन्तं विशदैर्मयूखैः वाचां प्रवाहैरनिवारितैस्ते मन्दाकिनीं मन्दयितुं क्षमन्ते स्वामिन् भवद्ध्यानसुधाभिषेकात् वहन्ति धन्याः पुलकानुबन्धम् अलक्षिते क्वापि निरूढमूलम् अङ्गेष्विवानन्दथुमङ्कुरन्तम् स्वामिन् प्रतीचा हृदयेन धन्याः त्वद्यानचन्द्रोदयवर्धमानम् अमान्तमानन्दपयोधिमन्तः पयोभिरक्ष्णां परिवाहयन्ति स्वैरानुभावास्त्वदधीनभावाः समृद्धवीर्यास्त्वदनुग्रहेण विपश्चितो नाथ तरन्ति माया वैहारिकीं मोहनपिञ्चिकां ते प्राङ्निर्मितानां तपसां विपाकाः प्रत्यग्रनिःश्रेयससम्पदो मे समेदिशीरंस्तव पादपद्मे सङ्कल्पचिन्तामणयः प्रणामाः विलुप्तमूर्धन्यलिपिक्रमाणां सुरेन्द्रचूडापदलालितानां त्वदङ्घ्रिराजीवरजः कणानां भूयान् प्रसादो मयि नाथ भूयात् परिस्फुरन्नूपुरचित्रभानु प्रकाशनिर्धूततमोऽनुषङ्गां पदद्वयीं ते परिचिन्महेन्तः प्रबोधराजीवविभातसन्ध्यां त्वत्किङ्करालङ्करणोचितानां त्वयैव कल्पान्तरपालितानां मञ्जुप्रणादं मणिनूपुरं ते मञ्जूषिकां वेदगिरां प्रतीमः सञ्चिन्तयामि प्रतिभादशास्थान् सन्धुक्षयन्तं समयप्रदीपान् विज्ञानकल्पद्रुमपल्लवाभं व्याख्यानमुद्रामधुरं करं ते चित्ते करोमि स्फुरिताक्षमालं सव्येतरं नाथकरं त्वदीयं ज्ञानामृतोदञ्चनलम्पटानां लीलाघटीयन्त्रमिवाश्रितानां प्रबोधसिन्धोररुणैः प्रकाशैः प्रवालसङ्घातमिवोद्वहन्तं विभावये देवसपुस्तकं ते वामं करं दक्षिणमाश्रितानां तमांसि भित्त्वा विशदैर्मयूखैः सम्प्रीणयन्तं विदुषश्चकोरान् निशामये त्वां नवपुण्डरीके शरद्घने चन्द्रमिव स्फुरन्तम्
दिशन्तु मे देव सदा त्वदीयाः दयातरङ्गानुचराः कटाक्षाः श्रोत्रेषु पुंसाममृतं क्षरन्तीं सरस्वतीं संश्रितकामधेनुं विशेषवित्पारिषदेषु नाथ विदग्धगोष्ठीसमराङ्गणेषु जिगीषतो मे कवितार्किकेन्द्रान् जिह्वाग्रसिंहासनमभ्युपेयाः त्वां चिन्तयन्स्त्वन्मयतां प्रपन्नः त्वमुद्गृह्णन् शब्दमयेन धाम्ना स्वामिन् समाजेषु समेधिशीय स्वच्छन्दवादाहवबद्धशूरः नानाविधानामगतिः कलानां न चापि तीर्थेषु कृतावतारः ध्रुवं तवानाथ परिग्रहायाः नवं नवं पात्रमहं दयायाः अकम्पनीयान्यपनीतिभेदैः अलङ्कृशीरन् हृदयं मदीयं शङ्काकळङ्कापगमोज्ज्वलानि तत्त्वानि संयञ्चि तव प्रसादात् व्याख्यामुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः व्याख्यामुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः वागर्थसिद्धिहेतोः पठत हयग्रीव संस्तुतिं भक्त्या कवितार्किककेसरिणा वेङ्कटनाथेन विरचितामेतां वागर्थसिद्धिहेतोः पठत हयग्रीव संस्तुतिं भक्त्या कवितार्किककेसरिणा वेङ्कटनाथेन विरचितामेतां कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।